हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगापिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथवत्यां हस्तिनारप्रबोधिनीम् श्रियं देवीमुपःपजे श्रीर्मा देवीर्जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान् तामिहोपःपजे श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदिष्टामुदाराम् तां पत्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीं मे नश्यतां तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽध बिल्वः तस्य फलानि तपसानि दन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्युम् ददातु मे क्षुत्पिपासापलाञ्ज्येष्ठामलक्ष्मीर्नाशजाम्यहम् अभूतिमसवृद्धिम् च सर्वान्निर्णु मे गृहात् गन्धद्वाराम् दुराधरिशाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीकुं सर्वभूतानां तामिहोपःपजे श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्यमधि श्रीश्रयतां यशः कर्तमेन प्रजाभूतापदिसम्भवकर्तमा श्रियं वासय मे कुले मातरं पत्तमालिनीम् आपस्रजन्तुस्निग्धानि चिक्ली तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आहार्त्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगापिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वानु विन्देजं पुरुषानहम् यस्यति प्रयतो भूत्वा जुहुजादाज्यमन्वहम् श्रियः पञ्चदशत्यञ्च श्रीकापस्तदतम् जपेत् आनन्दः कर्तमस्तीव चिक्लीत इति विश्रुताः अर्षयस्ते त्रयः पुत्रा श्रियं श्रीदेवि देवता पद्मानने पद्म ऊरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायितगोदायि धनदायि महाधने धनं मे त्रिशतां देवीं सर्वकामार्थ